आवामपि पश्यन्तु आचार्य। अत्र मुद्रणम् आरब्धमस्ति। अद्य अद्य यः विषयः आलोचनीयः वर्तते, सूत्रस्य अर्थः कथं भवति इति। सूत्रस्य अर्थः कथं भवति इति किमिदं? तत्र लौकिकम् उदाहरणं यदि स्वीकुर्मः तर्हि सौकर्यं भवति। तथापि गणितस्य एकम् उदाहरणम् आदौ पश्यामः। यथा अत्र इदमेकम् उदाहरणम् अत्र वर्तते। यत् इदं कोष्ठकम् अस्ति अथवा कंसः अस्ति, कंसात् बहिः इयं संख्या लिखिता वर्तते। गणितस्य नियमानुसारेण अस्य समाधानं किं स्यात्? तर्हि बहिः लिखिता संख्या अन्तः प्रत्येकं पदैः योजनीया इति आयते, एवमस्ति। तस्मात् एतद् यथा तथा अत्र अस्माकं यदि कश्चित् जनः एवं वाक्ये यदि कुर्मः तर्हि प्रातः एवं बहिः लिखितमस्ति, कोष्ठके अथवा कंसमध्ये इदं लिखितमस्ति, रामः वेदं पठति, लक्ष्मणः जलम् आनयति, प्रातः भरतः वृक्षान् सिञ्चति। तर्हि प्रातः इति अत्र साधारणं बहिः लिखितमस्ति, तस्य अयम् अर्थः स्यात् प्रातः। तस्य यदि कोष्ठकस्य विस्तारं कुर्मः तर्हि किं स्यात् इति चेत् प्रातः रामः वेदं पठति, प्रातः लक्ष्मणः जलम् आनयति, प्रातः भरतः वृक्षान् सिञ्चति इति एवं विस्तारः भवेत्। एवं किञ्चित् सौकर्यार्थं लिखामः। तर्हि अत्र यत् एकत्र लिखितं पदं तत् प्रत्येकं वाक्यैः युज्यते, तदा एव अर्थः सम्पूर्णः भवति। वक्ता भाषणकाले यदि एवं वदेत् प्रातः रामः वेदं पठति, लक्ष्मणः जलम् आनयति, भरतः वृक्षान् सिञ्चति इति यदि वाक्यानि क्रमेण वदेत्, परन्तु यः श्रोता तस्य तु अर्थबोधः स्यात्, त्रयः अपि प्रातः कार्यं कुर्वन्ति इति तस्य बोधः स्यात्, न वा? अत्र यदुक्तं प्रातः इति पदम् एकवारमेव उक्तं। प्रातः रामः वेदं पठति, प्रातः लक्ष्मणः जलम् आनयति, प्रातः भरतः वृक्षान् सिञ्चति इति अनुक्त्वा तेन उक्तं प्रातः रामः वेदं पठति, लक्ष्मणः जलम् आनयति, भरतः वृक्षान् सिञ्चति। तर्हि श्रोतुः कः बोधः स्यात्? यः श्रवणं करोति तस्य कः बोधः स्यात्? सः तु इदमेव गृह्णीयात्, रामः प्रातः वेदं पठति, लक्ष्मणः जलं प्रातः आनयति, भरतः वृक्षान् प्रातः सिञ्चति। तर्हि श्रोता किं करोति? एकवारम् उक्तं पदं, यथा इदम् एकवारम् उक्तं पदं प्रत्येकं वाक्येषु योजयित्वा अर्थं करोति, अर्थं बोधति इति लोके व्यवहारः अस्ति। अस्य एकम् उदाहरणम्, इतोपि एकम् उदाहरणं वयं पश्यामः। किं तदिति? किञ्चित् कौशलं कृतमस्ति, कियत् सफलं पश्यामः। यथा इदमेकम् उदाहरणं, कश्चित् जनः भाषते। प्रातः रामः वेदं पठति, लक्ष्मणः काव्यं, भरतः व्याकरणम्, आञ्जनेयः फलं खादति, सायं सुग्रीवः नगरं पश्यति इति वाक्यानि तेन उक्तानि। प्रातः रामः वेदं पठति, लक्ष्मणः काव्यं, भरतः व्याकरणम्, आञ्जनेयः फलं खादति, सायं सुग्रीवः नगरं पश्यति इति वाक्यानि उक्तानि। एतेभ्यः वाक्येभ्यः श्रोतुः अर्थबोधस्तु जायते। श्रोता अर्थं जानाति, अवगच्छति, न कोऽपि क्लेशः वर्तते। परन्तु वस्तुतः तेन किं, यः श्रोता वर्तते तेन किं बुद्धं?
सः जानाति प्रातः रामः वेदं पठति। लक्ष्मणः काव्यं किं पठति लिखति किं करोति? तर्हि सः एवमेव चिन्तयति, लक्ष्मणः काव्यं पठति। लक्ष्मणः काव्यं कदा पठति? लक्ष्मणः काव्यं प्रातः पठति। परन्तु प्रातः पठति इति पदद्वयम् अपि अस्मिन् वाक्ये नास्ति। तथापि अस्माकं तथा व्यवहारः वर्तते यत् एवं रूपेण उक्तं चेत् जनाः पूर्वम् उक्तानां केषाञ्चित् पदानां योग्यानां पदानां स्वतः आनयनं कुर्वन्ति, अग्रिमवाक्ये योजयन्ति, एवञ्च पदयोजनोत्तरम् अस्य वाक्यस्य समग्रम् अर्थं कुर्वन्ति। अन्यथा लक्ष्मणः काव्यम् इति एतावतः वाक्यस्य न कोऽपि अर्थः स्यात्, अथवा यः अर्थः स्यात् अनिष्टः अर्थः स्यात्। अस्य अर्थः कः भवेत्? लक्ष्मणः काव्यम् अस्ति, एवं भवति वा? यथा लक्ष्मणः शत्रुः वर्तते, लक्ष्मणः मित्रं वर्तते, तद्वत् लक्ष्मणः काव्यं वर्तते, एवम् अर्थस्तु न अभिप्रेतः। यदि भवेत्, परन्तु तथा अभिप्रेतः अर्थः नास्ति। किं भरतः व्याकरणमस्ति? यथा भरतः मित्रं, भरतः भ्राता, भरतः शत्रुः, तद्वत् भरतः व्याकरणम् इति अर्थः न अभिप्रेतः। परन्तु अस्य अस्माद् वाक्यात् अथवा वाक्यसमुदायात् श्रोता अर्थं सम्यक् गृह्णाति। कथं गृह्णाति? तर्हि सः वस्तुतः किं करोति? तस्य बुद्धौ अथवा चिन्तने सः किं किं करोति तद्विषये स सामान्यतः एवं करोति। वयं तानेव वाक्यानि अत्र अधः लिखामः। प्रातः रामः वेदं पठति, लक्ष्मणः काव्यं, भरतः व्याकरणम्, आञ्जनेयः फलं खादति, सायं सुग्रीवः नगरं पश्यति। तत्र किञ्चित् इत्थं वयं कथं सः इदं करोति इति विषये यदि चिन्तनं कर्तव्यं तर्हि सः किं किं करोति, तर्हि सः अत्र किं भवेत्? एतानि वाक्यानि गृहीत्वा पुनः अधः लिखामि। तर्हि अत्र किं करोति सः जनः? पठति इति पदम् आनयति। एवं किल? भवद्भिः भाषितुं शक्यते, चिन्ता नास्ति। प्रातः इत्यपि एकं पदम् उपरिष्टात् आनयति। एवञ्च अत्रापि भरतः प्रातः भरतः व्याकरणम्, अत्रापि पदम् आनेतव्यं स्यात्। किं तत्? पठति इत्येव आनयति। एवम् अधुना पश्यन्तु, चिन्तयन्तु, अस्मिन् वाक्ये किं प्रातः पदम् आगच्छेत्? भवतां भाषणे आगच्छेदेव। आगच्छेत्। साधु। किं पठति इति पदम् आगच्छेत्? अत्र पठति इति पदम् आनेतव्यं वा? नानेतव्यं। न आनेतव्यं। तत् भवद्भिरपि बुद्धं, मया किमपि नोक्तं, तथापि भवद्भिः उच्यते पठति इति पदं न आनेतव्यम्। एवञ्च अत्र सायं सुग्रीवः नगरं पश्यति। किम् अत्र प्रातः इति पदम् आनेतव्यं? न आनेतव्यम्। उपरिष्टात् फलम् इति पदं न आगतं, खादति इति पदं न आगतं, उपरिष्टात् न किमपि पदम् आगतम् अधुना, न वा? अधुना अत्र किं पदम् आयाति, किं पदं न आयाति इति विषये किञ्चित् चिन्तनं कर्तव्यम्। यथा अत्र किं कृतमस्ति? लक्ष्मणः काव्यम् इति वाक्ये पठति इति पदं नास्ति, प्रातः इति पदं नास्ति, परन्तु वयम् अत्र पश्यामः प्रातः पठति इति पदद्वयम् उपरिष्टात् वाक्यात् अधः आनीतम्। तर्हि इदं यत् पदस्य आनयनं, तद् आनयनम् अनुवृत्तिः इति उच्यते। अनुवृत्तिः, पदस्य अनुवृत्तिः, अथवा अत्र यथा वयं पदस्य अनुवृत्तिः अथवा पदम् अनुवर्तते, एवं रूपेण व्याकरणे भाषा वर्तते। पदस्य अनुवृत्तिः अथवा पदम् अनुवर्तते।
पदस्य अनुवर्तनम् इत्यपि भवितुमर्हति। पदस्य अनुवर्तनम्, अनुवृत्तिः, पदम् अनुवर्तते इति एवं रूपेण व्याकरणशास्त्रे वाक्यप्रयोगः भवति। तर्हि प्रातः इति पदम् अधः आनीतं, पूर्वं तत् नासीत्। अत्र पश्यामः चेत् यदा वक्त्रा उक्तं तदा अस्मिन् वाक्ये प्रातः इति पदं नासीत्, परन्तु यदा श्रोता अर्थम् अवगच्छति तदा तं यदि पृच्छामः, वद लक्ष्मणः कदा काव्यं, लक्ष्मणः किं करोति वद, सः वदेत् लक्ष्मणः पठति। लक्ष्मणः कदा पठति वद, तर्हि सः वदेत् लक्ष्मणः प्रातः पठति इति श्रोता एव उत्तरं दद्यात्। अर्थात् श्रोता इदम् अवगच्छति यत् प्रातः इति पदम् उत्तरत्र वाक्ये आनेतव्यं। पदस्य ईदृशम् आनयनम्, अनुकर्षणम्, आनयनम्, अनुकर्षणं, कर्षणम्, आकर्षणं वा यद्वा उच्यताम्, तद् किमुच्यते? अनुवर्तनम्, अनुवृत्तिः, पदम् अनुवर्तते। तर्हि सः पदम् अनुवर्तयति, तेन पदम् अनुवर्तनीयं। यः श्रोता वर्तते तेन किं कर्तव्यमस्ति? पदम् अनुवर्तनीयमस्ति, भवति, पदम् अनुवर्तनीयमस्ति। तर्हि इदम् अत्र किं, कः विषयः गतः एतावता? अल्पीयान् विषयः, यत् अनुवर्तनम् इति विषये अधुना किञ्चित्। अधुना इदं यत् पदम् अनुवर्तते, प्रातः इति पदम् अनुवर्तते, पठति इति पदम् अनुवर्तते, तर्हि वेदम् इति पदं न अनुवर्तते। कथं न? किम् अत्र कारणं? कारणं किमिति चेत् पूर्ववाक्ये यादृशं पदमस्ति तज्जातीयं पदं यदि अग्रे वर्तते तर्हि पूर्वतनवाक्यात् तत्पदं न आयाति। यथा वेदम् इति कर्मवाचकं पदमस्ति, कर्म बोधयति। तज्जातीयं कर्मबोधकम् अथवा कर्मद्योतकं, कर्मबोधकं किमपि पदं यदि अग्रिमवाक्ये स्यात् तर्हि वेदम् इति कर्मबोधकं, काव्यमपि कर्मबोधकं, समानजातीयं पदं, तस्मात् वेदम् इति पदं न अनुवर्तते। प्रातः इत्यस्य समानजातीयं पदं, समानजातीयम् इति सजातीयं पदम् अत्र अस्मिन् वाक्ये नासीत्। वयं पश्यामः अत्र अस्मिन् वाक्ये नासीत्, परन्तु तस्मादेव उपरिष्टात् वाक्यात् तद् आनीतम्। पठति, अत्र किमपि क्रियापदं नासीत्। वयं पश्यामः अत्र किमपि क्रियापदं नासीत्, परन्तु अतः एव पठति इति ईदृशम् अथवा एतद् जातीयं पदम् अत्र नासीत्, तस्मात् पठति इति पदम् अनुवर्तते। अग्रे भरतः व्याकरणम् इत्यपि वाक्ये प्रातः इत्यस्य सजातीयं पदं नासीत्, तस्मात् प्रातः इति अनुवर्तते। लक्ष्मणः नानुवर्तते, कुतः इति चेत् तत् सजातीयं पदं भरतः अत्र वर्तते। काव्यं न अनुवर्तते, कुतः इति चेत् व्याकरणमिति सजातीयं पदं तत्र वर्तते। परन्तु पठति इति रामः वेदं पठति इति अस्माद् वाक्यात् अत्र आनीतं। कुतः इति चेत् अत्र पठति इत्यस्य सजातीयं पदं अस्मिन् नासीत्। अग्रे अत्रापि प्रातः इत्यस्य सजातीयं पदं नासीत्, तस्मात् प्रातः आगतं। भरतः इत्यस्य अथवा रामः इत्यस्य सजातीयं पदम् अस्मिन् वाक्ये अस्ति, तस्मात् रामः इति पदं नागतं। वेदम् इति पदं नागतं, कुतः इति चेत् फलम् इति तत् सजातीयं पदम् अत्र वर्तते। परन्तु अत्र खादति इति क्रियापदम् अस्ति एव, तर्हि पठति इत्यस्य सजातीयं पदम् अस्मिन् वाक्ये आगतं, तस्मात् पठति इति पदं निवर्तते। तदा किम् उच्यते? यत् पदम् एतावता आगतं परन्तु अधुना न अग्रे न गच्छति, तर्हि तत्र एवं रूपेण शब्दप्रयोगः भवति, निवर्तते। इदं किञ्चित् वयम् अधः स्थापयामः, तेन किञ्चित् सौकर्यं भवेत्। तदा किमुच्यते? पदं निवर्तते। एवं तर्हि पठति इति पदं निवर्तते। अधुना यतोहि खादति इति पदं तत्र सजातीयं पदम् अस्ति। अग्रे सायं सुग्रीवः नगरं पश्यति, अत्र प्रातः इत्यस्य सजातीयं पदं
अस्ति तस्मात् प्रातः इति न अनुवर्तते, प्रातः इति अधुना निवर्तते। अथवा इदमेव वस्तुतः इदमेव मूलम् अस्ति, तस्मात् इदं स्वीकृत्य एव पश्यामि। तर्हि प्रातः इति पदं निवर्तते न अनुवर्तते। रामः इत्यस्य सजातीयं पदम् अत्र सुग्रीवः इति वर्तते, तस्मात् रामः इति पदं न आयाति। वेदम् इत्यस्यापि सजातीयं पदं नगरम् इति वर्तते, तस्मात् वेदम् इति न आयाति। पठति इत्यस्यापि सजातीयं पदम् अत्र वर्तते। अथवा इतः पूर्वतनं किं वाक्यमस्ति, अञ्जनेयः फलं खादति इति एव पूर्वतनं वाक्यं, प्रातस्तु अनुवृत्तिद्वारा लब्धम्। तर्हि अत्र खादति इति यत् पदमस्ति तद् अनुवर्तेत, परन्तु तदपि न अनुवर्तते। कुतः इति चेत् खादति इत्यस्य सजातीयं पदम् अत्र वर्तते। तस्मात् अनुवर्तने किं बीजं किं मूलं किं पदम् अनुवर्तनीयं किं न अनुवर्तनीयम् इति विषये चिन्तनं कर्तव्यं चेत् इदम् आयाति यत् तथाविधम् अर्थं यद् बोधयति तत् सजातीयं पदम् अग्रे अस्ति चेत् तत् यथा प्रातः इति तस्य सायम् इति पदम् आगतम्। अत्र कालसूचकम् अस्ति, क्रिया कदा भवति इति कालसूचकं पदमस्ति, तादृशं भिन्नकालसूचकं पदम् अत्र आगतं। तस्मात् प्रातः इति पदं न अनुवर्तते। तस्मात् अत्र पदस्य कालसूचकत्वमेव अत्र जातीयत्वेन ग्राह्यम्। एतत् सजातीयं पदं सायम् इति वर्तते। प्रातः इत्यस्य सजातीयं पदं पश्यति इति नास्ति इति वयं सुष्ठु बोद्धुं शक्नुमः। तर्हि एवं रूपेण यः श्रोता वर्तते सः उच्चारितात् वाक्यात् पदानि अग्रे योजयित्वा अर्थं करोति। एवं रूपेण लोके व्यवहारः वर्तते मान्यः, लोके एवं व्यवहारः वर्तते। तर्हि अस्य व्यवहारस्यैव पाणिनिना उपयोगः कृतः। लोके यथा व्यवहारः वर्तते तस्य उपयोगः एव पाणिनिना कृतः, एवञ्च सूत्राणि रचितानि। तदेव अत्र किञ्चित् कोष्टके दत्तमस्ति, किं किम् आयाति किं किं न आयाति इति स्पष्टं प्रदर्शितमस्ति। अधुना सूत्रेपि पाणिनिः एवमेव करोति। यत् अधिकारः इत्यादिकं यद् दृष्टमस्ति तत्र इदमेव पाणिनिना क्रियते। अत्र किं चिन्तनीयमस्ति अधुना इति चेत् इदं पदं कियत् दूरं गच्छति तस्य सामान्यं नियामकं तत् सजातीयं पदं यदि अग्रे आयाति तर्हि इदं निवर्तते इति एका युक्तिः लभ्यते। अथवा पाणिनिः क्वचित् स्वयमेव निर्देशं करोति। स्वरितेनाधिकारः इति उक्तमस्ति, एकं सूत्रमस्ति। क्वचित् स्वरितचिह्नं योजयति। स्वरितचिह्नं योज्यते चेत् तत्र पश्यामि, स्वरितचिह्नं योजयितुं शक्यते वा नैव। अत्र न योजयति, सङ्गणके तादृशी व्यवस्था अस्ति स्यादपि, परन्तु अधुना न लभ्यते। अनेनैव चालयामः। ईदृशं किमपि स्वरितचिह्नं योजितं चेत् इदं स्वरितचिह्नं दृष्ट्वा बोद्धव्यं यत् यः पूर्वतनः अधिकारः सः अधुना निवर्तते इति काचित् व्यवस्था पाणिनिना चिन्तिता वर्तते। भवतु तर्हि एवं रूपेण अत्र अधिकारः अथवा अनुवर्तनं कियत् दूरं गच्छति इति विषये चिन्ता कर्तव्या। एवं रूपेण सूत्रस्य अर्थः भवति। अवगम्यते? कोऽपि प्रश्नः प्रश्नोऽस्ति वा? उच्यताम्। एतावान् अंशः अवगतः वा? तत्र यथा वाक्यानि सन्ति तत्र यदि लक्ष्मणेन व्याकरणम् इति अस्ति तर्हि तस्य सजाति अपि नास्ति, तथापि तत्र पठति इति पदस्य तत्र पुनरावर्तनं न भवेत्। तत्र इदमपि बोद्धव्यं। तत्तु इतोपि सूक्ष्मं भवेत्। अधुना यत् त्वयोक्तं
तत्र किं यथा एवमस्ति किल, तत्र यदि काव्यमिति नपुंसकलिङ्गे वर्तते तत्र वयं किञ्चित् परिवर्तनं कुर्मः, इदं गृहीत्वा अन्ते संस्थाप्य अस्य अध्ययनं कुर्मः। काव्यं मास्तु, ग्रन्थम् इति कुर्मः। परन्तु वक्ता तत्र प्रातः रामः वेदं पठति, लक्ष्मणेन ग्रन्थः इत्यपि वक्तुं शक्नोति। इदं गतं, प्रातः रामः वेदं पठति लक्ष्मणेन ग्रन्थः इति एवं रूपेण उक्तवान्। तदा श्रोता किं करोति, पठति इत्यस्य परिवर्तनं कृत्वा अवगच्छति। एवञ्च वक्ता वदति प्रातः रामः वेदं पठति लक्ष्मणेन ग्रन्थः इति उक्तं, तस्मात् इदं तु अनुवृत्त्या एवं स करोति, परिवर्तनं करोति। स उक्तवान् इति स उक्तवान्। इति स उक्तवान् इति एवं वाक्यानि सन्ति। तदा एवं वाक्यसमुदाये का अनुवृत्तिः स्यात् इति प्रश्नः भवति। सम्यक् प्रश्नः उत्थापितः। तदा रामः वेदं पठति इत्यत्र इत्यस्मात् वाक्यात् प्रातः इति तु आनेतव्यं, तत्र चिन्ता नास्ति। परन्तु पठति इति साक्षात् तथैव पदं न आनीतं, पठ्यते इति कृतं, परिवर्तनं कृतम्। अत्र च अहं कथाम्, अत्र किं कुर्यात् सः, पठति इति कुर्यात् वा, पठति इति करोति वा? तर्हि श्रोता किं करोति, अहं कथां पठामि इति वाक्यं करोति। त्वया गीता तत्र पठ्यते इति करोति। अपरमपि जनाः रामायणम् इति उक्तवान् खलु। रामः प्रातः रामः वेदं पठति, जनाः रामायणम् इति उक्तवान्। तर्हि किं, जनाः रामायणं पठति, पठतः पठन्ति, पठसि पठतः पठत, पठामि पठावः पठामः, किं पदम् आवश्यकम्? पठन्ति पठन्ति इति श्रोता स्वयमेव चिन्तयति। अर्थात न केवलं पदम् अनुवर्तते, अपितु पदानाम् इष्टं परिवर्तनम् अपि भवति। श्रोता करोति, परिवर्तनं भवति। कर्तरि कर्मणि वचन विपरिणामः विभक्ति विपरिणामः इति बहुविधं परिवर्तनं भवति। एवं लोके व्यवहारः वर्तते, अस्यापि उपयोगः पाणिनिना कृतः अस्ति। अवगतम्? एवं भवति। अग्रे किञ्चित् यान् पाठः अद्यतनः अवशिष्टः। अत्रैव विरामं कुर्मः वा? एवमेवं किमपि न जातम्, अति लघु वर्तते। भवतु तर्हि अद्य विरमामः। धवलस्य अनुवादः श्रोतव्यः वर्तते, दूरवाण्या श्रोतुं शक्यते। नास्ति, किम् अनुवादः न कृतः? सिद्धः नास्ति। अतः एव स वदति एतावता अलमिति।